ततो विश्वं व्यग्रामदे जननजने अभि तस्माद् विराट जायत विराजो अशिपूर्णः सजातो अद्यरिश्चदा पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषाः देवा यज्ञवधन्वता वसन्तो अस्याशीताज्यम् ग्रीष्मयित्म शरत्तमिः सप्तस्यासंपरितयः त्रिःसप्तसमिधकृताः देवाय यज्ञम् तन्वाराः अबध्नन् पुरुषम् भसम् तैयज्ञम् बर्हिः प्रोक्षन् पुरुषम् जातमकृतः तेन देवा अयजन्त साध्यारुषयश्च ये तस्मादेज्ञात् सर्वभूतः सम्भृतम् प्रषदाज्ञम् पशुगस्ताग चक्रे वायव्यारे आरण्यान्यास्ते तस्मादेज्ञात् सर्वभूतः रक्षस्य मामि तज्ञे संहारुं विदग्ध।